ஸ்ரீமத் பாகவதம் 6வது ஸ்கந்தம் முதல் அத்தியாயம். ஷஷ்டஸ்கந்தः. அத பிரதமோऽध्यायः. ராஜோவாச்ச निर्वृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यदसंसृतिः प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुने योऽसावलिन प्रकृतेर्गुणसर्गः पुनः पुनः अधर्मलक्षणा नाना नरकाशानुवर्णिताः मन्वन्तरस्य व्याख्यात आद्यस्वायम्भुवो यतः प्रियव्रतोत्थानपदो वंशस्तच्चरितानि च द्वीपवर्षसमुद्रात्रि नद्युद्यानवनस्पतीन् धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवराणां च यथेदमसृजत् विभुः अधुनेह महाभाग यथैव नरकान्नरः नानोग्रयात् नान्येयात् तन्मे व्याख्यातुमर्हसि। श्रीशुक उवाच न चेदिहैवापचितं यतां हासः कृतस्य कुर्यान्मन उक्तिपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्तिग्मयातनाः तस्मात् पुरैवाश्विह पापनिष्कृतौ यतेतमृत्योरविभत्याद आत्मना दोषश्च दृष्ट्वा गुरुलाघवं यथा भिषक्चिकित्सेत रुजां निधानवित्। राजोवाच दृष्टश्रुप्ताभ्यां यत्पापं जानन्नपि आत्मनो हितं करोति भूयो विवश प्रायश्चित्तमथो कथम् क्वचिन्निर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमतो पार्थं मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच कर्मणा कर्म निर्हारो न ह्यात्यन्तिक इष्यते अविद्वदधिकारित्वात् प्रायश्चित्तं विमर्शनम् नाश्नतपत्यमेवान्नं व्याधयोभिभवन्ति हि एवं नियमकृद्राजन् शनिक्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाग्बुद्धिजं धीरा धर्मज्ञा श्रद्धयान्विताः क्षिपत्म्यघं महदपि वेणुगुल्ममिवानलः केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुन्वन्ति कात्स्येन निहारमिव भास्करः न तथा ह्यघवान् राजन् पूयेत तप आदिभिः यथा कृष्णार्पितप्राणस्तत्पुरुषनिषेवया श्रीचीनो ह्ययं लोके पन्थाक्षेमो अकूतोभयः सुशीला साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि जीर्णानि नारायणपराङ्मुखं न निष्पुनन्ति राजेन्द्र सुराकुम्भमिवापगाः सकृन्मन कृष्णपदारविन्दयोर् निवेशितं तद्गुणरागियैरिह न ते यमं पाशभृदश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि जीर्णनिष्कृताः अत्र चोदाहरन्तीमम् इतिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्तं निबोध मे कान्यकुब्जे द्विजः कश्चित् दासीपतिरजामिलः नाम्ना नष्टसदाचारो दास्या संसर्गदूषितः बन्ध्यक्षकैतवैः शौर्यैः गर्हितां वृत्तिमास्थितः
बिभ्रत्कुटुम्बम् आशीचेत् यातयामास देहिनः। एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन् नष्टाशीत्यायुषत्समाः। तस्य प्रवयसः पुत्रा दश तेषां तु योवमः। बालो नारायणो नाम्ना पित्रोषधयितो भृशम्। स बद्धहृदयस्तस्मिन् नर्भके कलभाषिणी निरीक्षमाणस्तल्लीला मुमुदे जरठो भृशम्। भुञ्जानप्रबिभन् कादन् बालकस्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकम्। स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मतिं चकार तनये बाले नारायणाह्वये। स पाशहस्तां स्त्रीं दृष्ट्वा पुरुषान् वृषधारुणान् वक्रतुण्डानार्ध्वं रोम्ण आत्मानं नेतुमागतान्। दूरे क्रीडनगासक्तं पुत्रं नारायणाह्वयम् प्लावितेन स्वरेणाचैराजुहावाकुलेन्द्रियः। निशम्यम्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तुर्नाम महाराज पार्षदा सहसापतन्। विकर्षतोऽन्तर्हृदयाद् दासीपतिमजामिलम् यमप्रेष्यान् विष्णुदूता वारयामासुरोजसा। ऊचो निषेधितास्तांस्ते वैवस्वतः पुरःसरा केयोऽयं प्रतिषेधारो धर्मराजस्य शासनम्। कस्य वा कुत आयाताः कस्मादस्य निषेधत किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः। सर्वे पद्मफलाशाक्षा पीतकौशेयवाससः किरीटिनकुण्डलिनो लश्यत्पुष्करमालिनः। सर्वे च नूत्नवयसा सर्वे चारुचतुर्भुजाः धनुर्निषङ्गासि गता शङ्खचक्राम्बुजश्रियः। दिशो वितिमिरालोका कुर्वन्तः स्वेन रोषिषा किमर्थं धर्मपालस्य किङ्करान्नो निषेधत। श्रीशुक उवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्योचो प्रहस्येदं मेघनिर्ह्रादया गिरा। विष्णुदूतावुचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः भृतधर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणम्। कथं स्विद्रियते दण्ड किं वास्य स्थानमीप्सितं दण्ड्या किं कारिणः सर्वे आहो स्वित्कतिचिन्नृणाम्। यमदूतावुचुः वेदप्रणिहितो धर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् स्वयंभूरिति शुश्रुम। येन स्वधौम्यमि भावा रजसत्त्वतमोमयाः गुणनामक्रियारूपे विभाव्यन्ते यथा तथम्। सूर्योऽग्निखं मरुद्गाव सोमसन्ध्याहनिदिशः खं कुक्कालो धर्म इति ह्येते दैह्यस्य साक्षिणः। एतैरधर्मो विज्ञातस्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः। सम्भवन्ति हि भद्राणि विपरीतानि चानघाः कारिणां गुणसङ्गोऽस्ति देहवान् न ह्यकर्मकृत्। येन यावान् यथा धर्मो वेगसमीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वै। एतेह देवप्रवरास्त्रैविध्यमुपलभ्यते भूतेषु गुणवैचित्र्यात् तथान्यत्रानुमीयते। वर्तमानोऽन्यया कालो गुणाभिज्ञापको यथा
एवं जन्मान्ययोरेतत् धर्माधर्मनिदर्शनम् मनसैव पुरे देव पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यथान्यस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेदपूर्वमपरं नष्टजन्म स्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदात् पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशोऽश्नुते तदेतषोडशकलं लिङ्गं शक्तित्रयं महत् दत्ते अनुसंसृतिं पुंसि हर्षशोकभयार्तिदाम् देह्यं योजितषड्वर्गो नेचन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यति न हि कश्चित् क्षणमपि चातुर्तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म गुणैः स्वभाविकैर्बलात् लब्ध्वा निमित्तम् अव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा येष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत् स एव न चिरादि शशाङ्कात् विलीयते अयं हि श्रुतसम्पन्नशीलवृत्तगुणालयः धृतव्रतो मृदुर्दान्तः सत्यवान् मन्त्रविच्युचिः गुर्वग्नि अदितिवृद्धानां शुश्रूषु निरहङ्कृतः सर्वभूतसुहृत्साधुर्मितवागनः श्रूयकः एकदा सोवनं यात पितृसन्देशकृद्विजः आदाय तत आवृत्त फलपुष्पसमित्कुशान् ददर्श कामिनं कञ्चित् शूत्रं सह पूजिष्यया पीत्वा च मधुर्मैरेयं मदाघूर्णितनेत्रया मत्तया विश्लग्तन्निव्या व्यपेतं निरपत्रपं क्रीडन्तमनुगायन्तं हसन्तमनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगमहृच्छयवशं सहसैव विमोहितः स्तम्भयन्नात्मान आत्मानं यावत् सत्त्वं यथा श्रुतं न शशाक समधातुं मनोमदनवेपितम् तन्निमित्तस्मरव्याजग्रहक्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्मात् विररामः तामेव तोषयामास पितृयेनार्थेन यावता ग्राम्यैर्मनोरमै कामे प्रसीदेत यथा तथा विप्रां स्वभार्यां प्रौढां कुले महति लम्बितां विससर्जाचिरात् पापस्वैरिण्यापाङ्गविद्धतिः यतस्ततशोपनिन्ये न्यायतो अन्यायतो धनं पभारास्या कुटुम्बिन्या कुटुम्बं मन्दधीरयम् यदसो शास्त्रमुल्लङ्घ्य स्वैराचार्यार्यगर्हितः अवर्तत चिरं कालमघायुरशुचिर्मलात् ततयेनं दण्डपाणे सकाशं कृतकिल्बिषं नेष्योमो अकृतनिर्वेशं यत्र दण्डेन शुध्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने प्रथमोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।